भगवद्गीते अध्याय हदिनाल्कु गुणत्रयविभागयोग वसुदेवसुतं देवं कंसचाणोरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णौ वन्दे जगद्गुरुं ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अत चतुर्दशोध्याय श्रीभगवाच परम भूय प्रवक्षा ज्ञा ज्ञानमुत्तम यज्ज्ञा मुनयस परां सिद्धिमित गता ज्ञानमुपाश्रि मम धर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ते च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्ममहद्यो निरहं बीजप्रदः सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहि नमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नातिज्ञानसङ्गेन चानग रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् प्रमादालस्य निद्राभिस् तन्नीबद्नाति भारत सत्वं सुखे संजयते रजः कर्मणि भारत ज्ञानमावृत्तय तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमस् त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानै यदा तदा विद्याद् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभा अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदाल्लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलेन मूढयो जायते। कर्मणः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसत्फलम् सत्त्वात्सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोऽहौ तमसो भवतोऽज्ञानमेव च ऊर्ध गति सत्स्थ मध्ये ठीसा जगन्गुणवृत्तिस्थ अदो गति तमसा यदा कर्ता द्रष्टाश्य गुणेभ्य परम वेत्ति मोधिगछति गुणानेतानतीत्यत्रीन् देही देहसमुद्भवान् जन्ममृत्युचरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन्गुणानेतान् अतीतो भवति प्रभो किमाचारकथै चैतां स्त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टिसम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योवतिष्ठति नेङ्गते समदुःखसुखस्वस्थ समलोष्ठाश्म काञ्चनः तुल्यप्रिया धीरस्तुल्यनिन्दात्मसंस्थितिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते माञ्चयोविचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व च शाश्वतस्य च धर्मस्य सुखसैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु